पुष्पां समर्पयामि तत्र श्री साईनाथ ब्रह्मणे नमः आसनार्थं पुष्पां समर्पयामि भवे भवेनि भवोद्भवाय नमः उभे आचमनीयं समर्पयामि तत्र श्री साईनाथाय नमः यज्ञापवीतार्थं समर्पये श्रियं ब्रह्म विष्णु शिवात्मक स्वरूपाय नमः पुष्पां समर्पयामि अम्मा अंदर కూడా ఓం శ్రీ సాయినాథాయ నమః అనుకుంటున్నాండి ఓం శ్రీ పార్వతీరాయ నమః కాళాధీరాయ నమః कालाय नमः कालकालाय नमः कालदर्पणमनाय नमः मृत्युंजयाय नमः अमत्याय नमः सत्याभयप्रदाय नमः जीवाधाराय नमः सर्वाधाराय नमः भक्तावसुधाय नमः भक्तावसुधाय नमः अन्नवस्त्रदाय नमः आरोग्यक्षेमदाय नमः धर्माङ्गलिदाय नमः बुद्धिहितप्रदाय नमः पुत्रमित्रकलशबन्धुदाय नमः योगक्षेमदाय नमः आपत्तान्धवे नमः आर्तबान्धवे नमः बुद्धिस्वर्गापवर्गप्रदाय नमः ओम प्रियाय नमः ओम प्रीतिवर्धनाय नमः ओम अंतर्यामे नमः सच्चिदात्मने नमः विराजराय नमः प्रेमप्रदाय नमः संदेहदिनो धन्यवादकर्मवासनाय नमः।